शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये व्यासम् वसिष्ठनप्तारम् शक्ते पौत्रमकल्मषम् पराशरात्मजम् वन्दे शुकतातम् तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकम् दैवतम् लोके किम् वाप्येकम् परायणम् स्तुवन्तः कम् कमर्चन्तः प्राप्नुयुर्मानवा शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किम् जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुम् देवदेवमनन्तम् पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षम् स्तुवन्नित्यम् सर्वदुःखादिगो भवेत् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम् एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् स्तवैरर्चेन्नरः सदा परमम् यो महत्तेजः परमम् यो महत्तपः परमम् यो महद्ब्रह्म परमम् यः परायणम् पवित्राणाम् पवित्रम् यो मङ्गलानाम् च मङ्गलम् दैवतम् देवतानाम् च भूतानाम् यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयम् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नाम् सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजम् शक्तिर्देवकीनन्दनः त्रिसामा हृदयम् तस्य शान्त्यर्थे विनियुज्यते विष्णुम् जिष्णुम् महाविष्णुम् प्रभविष्णुम् महेश्वरम् अनेकरूपदैत्यान्तम् नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजम् देवकीनन्दनः स्रष्टेति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः शङ्खभृन्नन्दकी चक्रीति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुसुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानम्
क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् माला क्लृप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयाधरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासा शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरकगघो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसम् रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शिवस्ताणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूशम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेश पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्टस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्ष प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतः साणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः
महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाधृतृक् महेश्वासो महीभक्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमां स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृतात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिबिविष्टप्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुश्शशबिन्दुः सुरेश्वरः औषधम् जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रतित प्राण प्राणधो वासवानुजः अपां निधिरधिष्ठानम् अप्रमत्त प्रतिष्ठितः स्कन्द स्कन्धधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिपेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्दिर्रुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभनो देवः श्रीगर्भः परमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्टः पुष्टः सुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राण प्राणदः प्रणवः पृतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानु प्रमाणम् बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री क्षमक्षामः समीहनः यज्ञयुज्यो महेज्यश्च क्रतुः सत्रम् सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुगतः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुब्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः
आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोऽमृतपः सोमः पुरुजित्पुरुषत्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वताम् पतिः जीवो विनयिता साक्षी मुकुन्दोमितविक्रमः अम्भोनिधिरनन्तात्मा महोदतिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिः कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढः सङ्घर्षणोच्युतः वरुणो वारणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा कण्ठपरशुर्दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामगः साम निर्वाणम् भेषजम् भिषक् सन्न्यासकृच्चमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृतात्मा संक्षेप्ता क्षेमकृच्चिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमताम्बरः श्रीधर श्रीस श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नोमितविक्रमः कालनेमिनिहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो धृप्तो दुर्धरोता पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एको नैकः स वक्कः किम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो घृता क्षीरचलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजोतन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वः शस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकः शृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्
समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिः शत्रुतापनः न्यग्रोधो दुम्भरोऽश्वत्थः शाणूरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतश्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्होर्ह प्रियकृत् प्रीतिवर्धनः विहाय स गतिर्ज्योतिः सुरुचिर्हुतभुक् विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनदमः कपिलः कपिरप्ययः स्वस्तितः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः शब्दादिकः शब्दसः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तः श्रीर्जितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासप्रजागरः ऊर्ध्वगः सत्पथाचार प्राणद प्रणवपणः प्रमाणम् प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वम् तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नादयेव च आत्मयोनिः स्वयम् जातो वैकानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इतीदम् कीर्तनीयस्य केशवस्य महात्मनः नाम्नाम् सहस्रम् दिव्यानामशेषेण प्रकीर्तितम् य इदम् शृणुयान्नित्यम् यश्चापि परिकीर्तयेत्
नाशुभम् प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धस्य शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाः भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रम् वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलम् याति प्राधान्यमेव च अचलाम् श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयम् क्वचिदाप्नोति वीर्यम् तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यम् भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानामशुभम् विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयम् नैवोपजायते इमम् स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्तिः श्रीधृतिः स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यम् न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानाम् भक्तानाम् पुरुषोत्तमे ध्यौ स चन्द्रार्कनक्षत्र कम् दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वम् स यक्षोरगराक्षसम् जगद्वशे वर्ततेदम् कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वम् तेजो बलम् धृतिः वासुदेवात्मकान्याहुः क्षेत्रम् क्षेत्रज्ञ एव च सर्वागमानामाचार प्रथमम् परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमञ्चेदम् जगन्नारायणोद्भवम् योगो ज्ञानम् तथा साङ्ख्यम् विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वम् जनार्दनात् एको विष्णुर्महद्भूतम् पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमम् स्तवम् भगवतो विष्णोर्व्यासेन कीर्तितम् पठेद्ययिच्छेत् पुरुषः श्रेयः प्राप्तुम् सुखानि च विश्वेश्वरमजम् देवम् जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नम इति अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानाम् त्राता भव जनार्दन श्रीभगवानुवाच यो माम् नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ॐ नम इति व्यास उवाच वासनाद्वासुदेवस्य वासितम् भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ॐ नम इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यम् श्रोतुमिच्छाम्यहम् प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे
सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम नाम वरानन ओम् नमः इति ब्रह्मोवाच नमोऽस्त्वनन्दाय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिण ओम् नमः इति सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो माम् ये जना पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमम् वहाम्यहम् परित्राणाय साधूनाम् विनाशाय च दुष्कृताम् धर्म संस्थापनार्थाय सम्भवामि युगे युगे आर्ता विषण्णाश्च शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः सङ्कीर्त्य नारायण शब्दमात्रम् विमुक्त दुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै नारायणायेति समर्पयामि। हरिः ओम् नाम्नाम् षष्ठसहस्रम् च ब्रूहि गार्ग्य महामते महालक्ष्म्या महादेव्या भुक्तिमुक्त्यर्थसिद्धये गार्ग्य उवाच सनत्कुमारमासीनम् द्वादशादित्यसन्निभम् अपृच्छन् योगिनो भक्त्या योगिनामर्थसिद्धये सर्वलौकिककर्मभ्यो विमुक्तानाम् हिताय वै भुक्तिमुक्तिप्रदम् जप्यम् अनुब्रूहि दयानिधे सनत्कुमार भगवन् सर्वज्ञोऽसि विशेषतः आस्तिक्यसिद्धये नॄणाम् क्षिप्रधर्मार्थसाधनम् खिद्यन्ति मानवा सर्वे धनाभावेन केवलम् सिद्ध्यन्ति धनिनोऽन्यस्य नैव धर्मार्थकामनाः दारिद्र्यध्वंसिनी नाम केन विद्या प्रकीर्तिता केन वा ब्रह्म विद्यापि केन मृत्युविनाशिनी सर्वासां सारभूतैका विद्यानाम् केन कीर्तिता प्रत्यक्षसिद्धिदा ब्रह्मन् तामाचक्ष्वदयानिधे साधु पृष्टम् महाभागा सर्वलोकहितैषिणः महतामेष धर्मश्च नान्येषामिति मे मतिः ब्रह्म विष्णु महादेव महेन्द्रादिमहः सम्प्रोक्तम् कथयाम्यद्य लक्ष्मी नाम सहस्रकम् यस्योच्चारणमात्रेण दारिद्र्योन्मुच्यते नरः किम् पुनस्तज्जपाज्जापि सर्वेष्टार्थानवाप्नुयात् अस्य श्रीलक्ष्मी दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य आनन्दकर्दमचिक्लीतेरिन्दिरासुतादयो महात्मानो महर्षयः अनुष्टुप्छन्दः विष्णुमाया शक्तिः महालक्ष्मी परा देवता श्रीमहालक्ष्मी प्रसादद्वारा सर्वेष्टार्थसिद्ध्यर्थे जपे विनियोगः ध्यानम्
पद्मनाभप्रियाम् देवीम् पद्माक्षीम् पद्मवासिनीम् पद्मवक्त्राम् पद्महस्ताम् वन्दे पद्मार्महर्निशम् पूर्णेन्दुवदनाम् दिव्यरत्नाभरणभूषिताम् वरदाभयहस्ताढ्याम् ध्यायेच्चन्द्रसहोदरी इच्छारूपाम् भगवतः सच्चिदानन्दरूपिणीम् सर्वज्ञाम् सर्वजननीम् विष्णुवक्षस्थलालयाम् दयाळुमनिशम् ध्यायेत् सुखसिद्धिस्वरूपिणी नित्यागतानन्तनित्यानन्दिनी जनरञ्जनी नित्यप्रकाशिनी चैव स्वप्रकाशस्वरूपिणी महालक्ष्मीर्महाकाली महाकन्या सरस्वती भोगवैभवसन्धात्री भक्तानुग्रहकारिणी ईशावास्या महामाया महादेवी महेश्वरी हृल्लेखा परमाशक्तिर्मातृका बीजरूपिणी नित्यानन्दा नित्यबोधानादिनी जनमोदिनी सत्यप्रत्ययनी चैव स्वप्रकाशात्मरूपिणी त्रिपुरा भैरवी विद्या हंसा वागीश्वरी शिवा वाग्देवी च महारात्रिः कालरात्रिस्त्रिलोचना भद्रकाली कराळी च महाकाली तिलोत्तमा काली कराळवक्त्रान्ता कामाक्षी कामदा शुभा चण्डिका चण्डरूपेशा चामुण्डा चक्रधारिणी त्रैलोक्यजयिनी देवी त्रैलोक्यविजयोत्तमा सिद्धलक्ष्मी क्रियालक्ष्मीर्मोक्षलक्ष्मी प्रसादिनी उमा भगवती दुर्गा चान्द्री दाक्षायणी शिवा प्रत्यङ्गिराधरा वेला लोकमाता हरिप्रिया पार्वती परमादेवी ब्रह्मविद्याप्रदायिनी अरूपा बहुरूपा च विरूपा विश्वरूपिणी पञ्चभूतात्मिका वाणी पञ्चभूतात्मिका परा काली मा पञ्चिका वाग्मी हविप्रत्यधिदेवता देवमाता सुरेशाना देवगर्भाम्बिका धृतिः संख्या जातिः क्रिया शक्तिः प्रकृतिर्मोहिनी मही यज्ञविद्या महाविद्या गुह्यविद्या विभावरी ज्योतिष्मती महामाता सर्वमन्त्रफलप्रदा दारिद्र्यध्वंसिनी देवी हृदयग्रन्थिभेदिनी सहस्रादित्यसङ्काशा चन्द्रिका चन्द्ररूपिणी गायत्री सोमसम्भूतिः सावित्री प्रणवात्मिका शङ्करी वैष्णवी ब्राह्मी सर्वदेव नमस्कृता सेव्य दुर्गा कुबेराक्षी करवीरनिवासिनी जया च विजया चैव जयन्ती चापराजिता कुब्जिका कालिका शास्त्री वीणा पुस्तकधारिणी सर्वज्ञशक्तिः श्रीशक्तिर्ब्रह्म विष्णु शिवात्मिका इडा पिङ्गलिका मध्या मृणाली तन्तुरूपिणी यज्ञेशानी प्रथा दीक्षा दक्षिणा सर्वमोहिनी अष्टाङ्गयोगिनी देवी निर्बीजध्यानगोचरा सर्वतीर्थस्थिता शुद्धा सर्वपर्वतवासिनी वेदशास्त्रप्रभा देवी षडङ्गादिपदक्रमा शिवा धात्री शुभानन्दा यज्ञकर्मस्वरूपिणी व्रतिनी मेनका देवी ब्रह्माणी ब्रह्मचारिणी एकाक्षरपरा तारा भवबन्धविनाशिनी विश्वम्भरा धरा धारा निराधाराधिकस्वरा
राकाकुहूरमावास्या पूर्णिमानुमतिद्युतिः सिनीवाली शिवावस्या वैश्वदेवी पिशङ्गिला पिप्पला च विशालाक्षी रक्षोघ्नी वृष्टिकारिणी दुष्टविद्राविणी देवी सर्वोपद्रवनाशिनी शारदा शरसन्धाना सर्वशस्त्रस्वरूपिणी युद्धमध्यस्थिता देवी सर्वभूतप्रभञ्जनी अयुद्धा युद्धरूपा च शान्ता शान्तिस्वरूपिणी गंगा सरस्वती वेणी यमुना नर्मदापगा समुद्रवसनावासा ब्रह्माण्ड श्रोणिमेखला पञ्चवक्त्रा दशभुजा शुद्धस्फटिकसन्निभा रक्ता कृष्णासिता पीता सर्ववर्णा निरीश्वरी कालिका चक्रिका देवी सत्या तु बटुका स्थिता तरुणी वारुणी नारी ज्येष्ठा देवी सुरेश्वरी विश्वम्भराधरा कर्त्री गणार्गणविभञ्जनी सन्ध्या रात्रिर्दिवा ज्योत्स्ना कला काष्ठानिमेषिका उर्वी कात्यायनी शुभ्रा संसारार्णवतारिणी कपिला कीलिका शोका मल्लिका नवमालिका देविका नन्दिका शान्ता भञ्जिका भयभञ्जिका कौशिकी वैदिकी देवी सौरी रूपाधिकातिभा दिग्वस्त्रा नववस्त्रा च कन्यका कमलोद्भवा श्री सौम्यलक्षणातीत दुर्गा सूत्रप्रबोधिका श्रद्धा मेधा कृति प्रज्ञा धारणा कान्तिरेव च श्रुतिस्मृतिर्धृतिर्धन्या भूतिरिष्टिर्मणीषिणी विरक्तिर्व्यापिनी माया सर्वमाया प्रभञ्जनी महेन्द्री मन्त्रिणी सिंही चेन्द्रजालस्वरूपिणी अवस्थात्रय निर्मुक्ता गुणत्रय विवर्जिता ईषणात्रय निर्मुक्ता सर्वरोग विवर्जिता योगी ध्यानान्तगम्या च योगध्यानपरायणा त्रयी शिखा विशेषज्ञा वेदान्तज्ञानरूपिणी भारती कमला भाषा पद्मा पद्मवती कृतिः गौतमी गोमती गौरीर्ईशानाहं सवाहिनी नारायणी प्रभाधारा जाह्नवी शङ्करात्मजा चित्रघण्टा सुनन्दा श्रीर्मानवी मनुसम्भवा स्तम्भिनी क्षोभिणी मारी भ्रामिणी शत्रुमारिणी मोहिनी द्वेषिणी वीरा अघोरा रुद्ररूपिणी रुद्रैकादशिनी पुण्या कल्याणी लाभकारिणी देवदुर्गा महादुर्गा स्वप्नदुर्गाष्टभैरवी सूर्यचन्द्राग्निरूपा च ग्रहनक्षत्ररूपिणी बिन्दुनादकलातीता बिन्दुनादकलात्मिका दशवायुजयाकारा कला षोडश संयुता काश्यपी कमला देवी नादचक्रनिवासिनी मृडाधारा स्थिरा गुह्या देविका चक्ररूपिणी अविद्या शार्वरी भुञ्जा जम्भासुरनिबर्हिणी श्रीकाया श्रीकला शुभ्रा कर्म निर्मूलकारिणी आदिलक्ष्मीर्गुणाधारा पञ्चब्रह्मात्मिका परा श्रुतिर्ब्रह्ममुखावासा सर्वसम्पत्तिरूपिणी मृतसञ्जीवनी मैत्री कामिनी कामवर्जिता निर्वाणमार्गदा देवी हंसिनी काशिका क्षमा सपर्या गुणिनी भिन्ना निर्गुणा खण्डिता शुभा
स्वामिनी वेदिनी शक्या शाम्बरी चक्रधारिणी दण्डिनी मुण्डिनी व्याघ्री शिखिनी सोमसंहतिः चिन्तामणिश्चिदानन्द पञ्चबाणा प्रबोधिनी बाणश्रेणिः सहस्राक्षी सहस्रभुजपादुका सन्ध्यावलिस्त्रिसन्ध्याख्या ब्रह्माण्डमणिभूषणा वासवी वारुणी सेना कुलिका मन्त्ररञ्जनी जितप्राणस्वरूपा च कान्ता काम्यवरप्रदा मन्त्रब्राह्मण विद्यार्थानादरूपा हविष्मती आथर्वणि श्रुतिः शून्या कल्पनावर्जिता सती सत्ता जातिः प्रमामेया प्रमितिः प्राणदा गतिः अवर्णा पञ्चवर्णा च सर्वदा भुवनेश्वरी त्रैलोक्यमोहिनी विद्या सर्वभर्त्रीक्षराक्षरा हिरण्यवर्णा हरिणी सर्वोपद्रवनाशिनी कैवल्यपदवी रेखा सूर्यमण्डलसंस्थिता सोममण्डलमध्यस्था वह्निमण्डलसंस्थिता वायुमण्डलमध्यस्था व्योममण्डलसंस्थिता चक्रिका चक्रमध्यस्था चक्रमार्गप्रवर्तिनी कोकिला कुलचक्रेशा पक्षतिः पङ्क्तिपावनी सर्वसिद्धान्तमार्गस्था षड्वर्णावरवर्जिता शररुद्रहराहन्त्री सर्वसंहारकारिणी पुरुषा पौरुषी तुष्टिः सर्वतन्त्रप्रसूतिका अर्धनारीश्वरी देवी सर्वविद्याप्रदायिनी भार्गवी भूजुषी विद्या सर्वोपनिषदा स्थिता व्योमकेशाखिलप्राणा पञ्चकोशविलक्षणा पञ्चकोशात्मिका प्रत्यक् पञ्चब्रह्मात्मिका शिवा जगज्जराजनित्री च पञ्चकर्मप्रसूतिका वाग्देव्याभरणाकारा सर्वकाम्यस्थिता स्थितिः अष्टादश चतुष्षष्टिपीठिका विद्यया युता कालिकाकर्षणश्यामा यक्षिणी किन्नरेश्वरी केतकी मल्लिका शोकवाराही धरणी ध्रुवा नारसिंही महोग्रास्या भक्तानामार्तिनाशिनी अन्तर्बला स्थिरा लक्ष्मीर्जरामरणनाशिनी श्रीरञ्जिता महामाया सोमसूर्याग्निलोचना अदितिर्देवमाता च अष्टपुत्राष्टयोगिनी अष्टप्रकृतिरष्टाष्टविभ्राजद्विकृताकृतिः दुर्भिक्षध्वंसिनी देवी सीता सत्या च रुक्मिणी ख्यातिजा भार्गवी देवी देवयोनिस्तपस्विनी शाकम्भरी महाशोणा गरुडोपरि संस्थिता सिंहगा व्याघ्रगा देवी वायुगा च महादृगा अकारादिक्षकारान्ता सर्वविद्याधिदेवता मन्त्रव्याख्यान निपुणा ज्योतिश्शास्त्रैकलोचना इडा पिङ्गलिका मध्या सुषुम्ना ग्रन्थिभेदिनी कालचक्राश्रयोपेता कालचक्रस्वरूपिणी वैशारदी मतिश्रेष्ठा वरिष्ठा सर्वदीपिका वैनायकी वरारोहा श्रोणिवेला बहिर्बलिः जम्भिनी जृम्भिणी जम्भकारिणी गणकारिका शरिणी चक्रिकानन्ता सर्वव्याधिचिकित्सकी देवकी देवसङ्काशा वारिधिः करुणाकरा शर्वरी सर्वसम्पन्ना सर्वपापप्रभञ्जनी एकमात्रा द्विमात्रा च त्रिमात्रा च तथा परा
अर्धमात्रा परा सूक्ष्मा सूक्ष्मार्थार्थ परा परा एकवीरा विशेषाख्या षष्ठी देवी मनस्विनी नैष्कर्म्या निष्कला लोका ज्ञानकर्माधिका गुणा सबन्ध्वानन्द सन्दोहा व्योमाकारा निरूपिता गद्यपद्यात्मिका वाणी सर्वालङ्कार संयुता साधुबन्धपदन्यासा सर्वौपोघटिका बलिः षट्कर्मा कर्कशाकारा सर्वकर्म विवर्जिता आदित्यवर्णा चापर्णा कामिनी वररूपिणी ब्रह्माणि ब्रह्मसन्ताना वेदवागीश्वरी शिवा पुराणन्यायमीमांसा धर्मशास्त्रागमश्रुता सद्यो वेदवती सर्वा हंसी विद्याधिदेवता विश्वेश्वरी जगद्धात्री विश्वनिर्माणकारिणी वैदिकी वेदरूपा च कालिका कालरूपिणी नारायणी महादेवी सर्वतत्त्वप्रवर्तिनी हिरण्यवर्णरूपा च हिरण्यपदसम्भवा कैवल्यपदवी पुण्या कैवल्यज्ञानलक्षिता ब्रह्मसम्पत्तिरूपा च ब्रह्मसम्पत्तिकारिणी वारुणी वारुणाराध्या सर्वकर्मप्रवर्तिनी एकाक्षरपरा युक्ता सर्वदारिद्र्यभञ्जिनी पाशाङ्कुशान्विता दिव्या वीणा व्याख्याक्षसूत्रभृत् एकमूर्तिस्त्रये मूर्तिर्मधुकैटभञ्जिनी साङ्ख्या साङ्ख्यवती ज्वाला ज्वलन्ती कामरूपिणी जाग्रती सर्वसम्पत्तिः सुषुप्ता स्वेष्टदायिनी कपालिनी महादंष्ट्रा भ्रुकुटी कुटिलानना सर्वावासा सुवासा च बृहत्यष्टिश्च शक्वरी छन्दो गणप्रतिष्ठा च कल्माशी करुणात्मिका चक्षुष्मती महाघोषा खड्गचर्मधरा शनिः शिल्पवैचित्र्यविद्योता सर्वतो भद्रवासिनी अचिन्त्यलक्षणाकारा सूत्रभाष्यनिबन्धना सर्ववेदार्थसम्पत्तिः सर्वशास्त्रार्थमातृका अकारादिक्षकारान्त सर्ववर्णकृतस्थला सर्वलक्ष्मीः सदानन्दा सारविद्या सदाशिवा सर्वज्ञा सर्वशक्तिश्च खेचरी रूपगोच्छ्रुता अणिमादिगुणोपेता पराकाष्ठा परागतिः हंसयुक्तविमानस्था हंसारूढा शशिप्रभा भवानी वासनाशक्तिराकृतिस्थाखिलाखिला तन्त्रहेतुर्विचित्राङ्गी व्योमगङ्गा विनोदिनी वर्षा च वार्षिकी चैव ऋग्यजुस्सामरूपिणी महानदी नदी पुण्या अगण्यागण्यगुणक्रिया समाधिगतलभ्यार्था श्रोतव्या स्वप्रिया घृणा नामाक्षरपरा देवी उपसर्गनखाञ्चिता निपातोरुद्वयी जङ्घा मातृका मन्त्ररूपिणी आसीना च शयाना च तिष्ठन्ती धावनाधिका लक्ष्यलक्षणयोगाढ्या ताद्रूप्यगणनाकृतिः सैकरूपा नैकरूपा सेन्दुरूपा तदाकृतिः समासतद्धिताकारा विभक्तिवचनात्मिका स्वाहाकारा स्वधाकारा श्रीपत्यर्धाङ्गनन्दिनी गम्भीरा गहना गुह्या योनिलिङ्गार्धधारिणी शेषवासुकि संसेव्या चपला वरवर्णिनी
कारुण्यागार सम्पत्तिः कीलकृन्मन्त्रकीलिका शक्तिबीजात्मिका सर्वमन्त्रेष्टाक्षयकामना आग्नेयी पार्थिवा आप्या वायव्या व्योमकेतना सत्यज्ञानात्मिकानन्दा ब्राह्मी ब्रह्म सनातनी अविद्यावासना माया प्रकृतिः सर्वमोहिनी शक्तिर्धारण शक्तिश्च चिदचिच्छक्तियोगिनी वक्त्रारुणा महामाया मरीचिर्मदमर्दिनी विराट् स्वाहा स्वधा शुद्धा निरूपास्ति सुभक्तिगा निरूपिता द्वये विद्या नित्या नित्यस्वरूपिणी वैराजमार्गसञ्चारा सर्वसत्पददर्शिनी जालन्धरी मृडानी च भवानी भवभञ्जनी त्रैकालिकज्ञानतन्तुस्त्रिकालज्ञानदायिनी नादातीता स्मृतिप्रज्ञा धात्री रूपा त्रिपुष्करा पराजिता विधानज्ञा विशेषितगुणात्मिका हिरण्यकेशिनी हेम ब्रह्मसूत्रविचक्षणा असङ्ख्येय परार्धान्तस्वरव्यञ्जनवैखरी मधुजिह्वा मधुमती मधुमासोदया मधुः माधवी च महाभागा मेघगम्भीरनिस्वना ब्रह्म विष्णु महेशादिज्ञातव्यार्थविशेषगा नाभौ वह्निशिखाकारा ललाटे चन्द्रसन्निभा भ्रूमध्ये भास्कराकारा सर्वताराकृतिर्हृदि कृत्तिकादिभरण्यन्त नक्षत्रेष्ट्यार्चितोदया ग्रहविद्यात्मिका ज्योतिर्ज्योतिर्विन्मति जीविका ब्रह्माण्डगर्भिणी बाला सप्तावरणदेवता वैराजोत्तम साम्राज्य कुमारकुशलोदया बगळा भ्रमराम्बा च शिवदूती शिवात्मिका मेरुविन्ध्याति संस्थाना काश्मीरपुरवासिनी योगनिद्रा महानिद्रा विनिद्रा राक्षसाश्रिता सुवर्णदा महागङ्गा पञ्चाख्या पञ्चसंहतिः सुप्रजाता सुवीरा च सुपोषा सुपतिः शिवा सुगृही रक्तबीजान्ता हतकन्दर्पजीविता समुद्रव्योम मध्यस्था समबिन्दुसमाश्रया सौभाग्यरसजीवातुः सारासारविवेकदृक् त्रिवल्यादिसुपुष्टाङ्गा भारती भरताश्रिता नादब्रह्ममयी विद्या ज्ञानब्रह्ममयी परा ब्रह्मनाडी निरुक्तिश्च ब्रह्मकैवल्यसाधनम् कालिकेय महोदार वीर्यविक्रमरूपिणी बडवाग्निशिखा वक्त्रा महाकबलदर्पणा महाभूता महादर्पा महासारा महाक्रतुः पञ्चभूत महाग्रासा पञ्चभूताधिदेवता सर्वप्रमाणा सम्पत्तिः सर्वरोगप्रतिक्रिया ब्रह्माण्डान्तर्बहिर्व्याप्ता विष्णुवक्षो विभूषिणी शङ्करी विधिवक्त्रस्था प्रवरावरहेतुकी हेममाला शिखामाला त्रिशिखा पञ्चमोचना सर्वागम सदाचार मर्यादा यातु भञ्जनी पुण्यश्लोक प्रबन्धाढ्या सर्वान्तर्यामि रूपिणी सामगान समाराध्या श्रोतृकर्णरसायना जीवलोकैकजीवातुर्भद्रोदारविलोकना तटित्कोटिलसत्कान्तिस्तरुणी हरिसुन्दरी
मीननेत्रा च सेन्द्राक्षी विशालाक्षी सुमङ्गला सर्वमङ्गलसम्पन्ना साक्षान्मङ्गलदेवता देहवृद्दीपिका दीप्तिर्जिह्वा पापप्रणाशिनी अर्धचन्द्रोल्लसद्दंष्ट्रा यज्ञवाटी विलासिनी महादुर्गा महोत्साहा महादेववलोदया डाकिनीड्या शाकिनीड्या साकिनीड्या समस्तजुट निरङ्कुशा नाकिवन्द्या षडाधाराधिदेवता भुवनज्ञानिनि श्रेणी भुवनाकारवल्लरी शाश्वती शाश्वताकारा लोकानुग्रहकारिणी सारसी मानसी हंसी हंसलोकप्रदायिनी चिन्मुद्रालङ्कृतकरा कोटिसूर्यसमप्रभा सुखप्राणिशिरोरेखा नददृष्टप्रदायिनी सर्वसाङ्कर्यदोषघ्नी क्षुद्रजन्तुभयघ्नी च विषरोगादिभञ्जनी सदा शान्ता सदा शुद्धा गृहच्छिद्रनिवारिणी कलिदोषप्रशमनी कोलाहलपुरस्थिता गौरी लाक्षणिकी मुख्या जगन्याकृतिवर्जिता माया विद्या मूलभूता वासवी विष्णुचेतना वादिनी वसुरूपा च वसुरत्नपरिच्छदा छान्दसी चन्द्रहृदया मन्त्रस्वच्छन्दभैरवी वनमाला वैजयन्ती पञ्चदिव्यायुधात्मिका पीताम्बरमयी चञ्चत्कौस्तुभा हरिकामिनी नित्या तथ्या रमा रामा रमणी मृत्युभञ्जनी ज्येष्ठा काष्ठा धनिष्ठान्ता शराङ्गी निर्गुणप्रिया मैत्रेया मित्रविन्दा च शेष्यशेषकलाशया वाराणसी वासलभ्या च आर्यावर्तजनस्तुता जगदुत्पत्तिसंस्थानसंहारत्रयकारणम् त्वमम्ब विष्णु सर्वस्वम् नमस्तेऽस्तु महेश्वरी नमस्ते सर्वलोकानां जनन्यै पुण्यमूर्तये सिद्धलक्ष्मीर्महाकाली महालक्ष्मी नमोऽस्तु ते सद्यो जातादिपञ्चाग्निरूपा पञ्चकपञ्चकम् यन्त्रलक्ष्मीर्भवत्यादिराद्याद्येते नमो नमः सृष्ट्यादिकारणाकारवितते दोषवर्जिते जगल्लक्ष्मीर्जगन्मातर्विष्णुपत्नि नमोऽस्तु ते नवकोटिमहाशक्तिसमुपास्य पदाम्बुजे कनत्संवर्णरत्नाढ्य सर्वाभरणभूषिते अनन्तनित्यमहिषी प्रपञ्चेश्वरनायकी अत्युच्छ्रुतपदान्तस्थे परमव्योमनायकी नाकपृष्ठगताराध्ये विष्णुलोकविलासिनी वैकुण्ठराजमहिषी श्रीरङ्गनगराश्रिते रङ्गनायकि भूपुत्री कृष्णे वरदवल्लभे कोटिब्रह्मादिसंसेव्ये कोटिरुद्रादिकीर्तिते मातुलुङ्गमयम् खेटम् सौवर्णचषकम् तथा पद्मद्वयम् पूर्णकुम्भम् कीरम् च वरदाभये पाशमङ्कुशकम् शङ्खम् चक्रम् शूलम् कृपाणिकाम् धनुर्बाणौ चाक्षमालाम् चिन्मुद्रामपि बिभ्रति अष्टादशभुजे लक्ष्मी महाष्टादशपीठगे भूमिनीलादिसंसेव्ये स्वामि चित्तानुवर्तिनी पद्मे पद्मालये पद्मी पूर्णकुम्भाभिषेचिते इन्दिरेन्दिन्दिराभाक्षी क्षीरसागरकन्यके भार्गवित्वम् स्वतन्त्रेच्छा वशीकृतजगत्पतिः
मङ्गलम् मङ्गलानाम् त्वम् देवतानाम् च देवता त्वमुत्तमोत्तमानाम् च त्वम् श्रेयः परमामृतम् धनधान्याभिवृद्धिश्च सार्वभौमसुखोच्छ्रया आन्दोलिकादिसौभाग्यम् मत्ते भाति महोदयः पुत्रपौत्राभिवृद्धिश्च विद्याभोगबलादिकम् आयुरारोग्यसम्पत्तिरष्टैश्वर्यम् त्वमेव हि परमेश विभूतिश्च सूक्ष्मात् सूक्ष्मतरा गतिः सदयापाङ्गसन्दत्त ब्रह्मेन्द्रादिपदस्थितिः अव्याहतमहाभाग्यम् त्वमेवाक्षोभ्यविक्रमाः समन्वयश्च वेदानाम् अविरोधस्त्वमेव हि निःश्रेयसपदप्राप्तिसाधनम् फलमेव च श्रीमन्त्रराजराज्ञी च श्रीविद्याक्षेमकारिणी श्रीम् बीजजपसन्तुष्टा ऐं ह्रीं श्रीम् बीजपालिका प्रपत्तिमार्गसुलभा विष्णुप्रथमकिङ्करी क्लीङ्कारार्थसवित्री च सौमङ्गल्याधिदेवता श्रीषोडशाक्षरी विद्या श्रीयन्त्रपुरवासिनी सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते पुनः पुनर्नमस्तेऽस्तु साष्टाङ्गमयुतम् पुनः सनत्कुमार उवाच एवम् स्तुता महालक्ष्मीर्ब्रह्मरुद्रादिभिः सुरैः नमद्भिरार्तैर्दीनैश्च निःस्वत्वैर्भोगवर्जितैः ज्येष्ठाजुष्टैश्च निःश्रीकैः संसारास्वपरायणैः विष्णुपत्नी ददौ तेषाम् दर्शनम् दृष्टितर्पणम् शरत्पूर्णेन्दुकोट्याभधवलापाङ्गवीक्षणैः सर्वान् सत्त्वसमाविष्टान् चक्रे हृष्टावरम् ददौ महालक्ष्मीरुवाच नाम्नाम् साष्टसहस्रम् मे प्रमादाद्वापि यः सकृत् कीर्तयेत् तत्कुले सत्यम् वसाम्याचन्द्रतारकम् किम् पुनर्नियमाज्जप्तुर्मदेकशरणस्य च मातृवत्सानुकम्पाहम् पोषकी स्यामहर्निशम् मन्नामस्तव ताम् लोके दुर्लभम् नास्ति चिन्तितम् मत्प्रसादेन सर्वेऽपि स्वस्वेष्टार्थमवाप्स्यथ लुप्तवैष्णवधर्मस्य मद्व्रतेष्ववकीर्णिनः भक्तिप्रपत्तिहीनस्य वन्द्यो नाम्नाम् स्तवोऽपि मे तस्मादवश्यम् तैर्दोषैर्विहीनः पापवर्जितः जपेत् साष्टसहस्रम् मे नाम्नाम् प्रत्यहमादरात् साक्षादलक्ष्मीपुत्रोऽपि दुर्भाग्योऽप्यलसोऽपि वा अप्रयत्नापि मूढापि विकलः पतितोऽपि च अवश्यम् प्राप्नुयाद्भाग्यम् मत्प्रसादेन केवलम् स्पृहेयमचिराद्देव वरदानाय जापिनः ददामि सर्वमिष्टार्थम् लक्ष्मीति स्मरताम् ध्रुवम् सनत्कुमार उवाच इत्युक्त्वान्तर्दधे लक्ष्मीर्वैष्णवी भगवत्कला इष्टापूर्तम् च सुकृतम् भागधेयम् च चिन्तितम् स्वम् स्वम् स्थानम् च भोगम् च विजयम् लेभिरे सुराः तदेतत्प्रवदाम् यद्य लक्ष्मी नाम सहस्रकम् योगिनः पठत क्षिप्रम् चिन्तिताथा न वाप्स्यथ गार्ग्य उवाच
सनत्कुमारो योगीन्द्र इत्युक्त्वा स दयानिधिः अनुगृह्य ययौ क्षिप्रम् तांश्च 12 योगिनः तस्मादेतद्रहस्यम् च गोप्यम् जप्यम् प्रयत्नतः अष्टम्याम् च चतुर्दश्याम् नवम्याम् भृगुवासरे पौर्णमास्याममायाम् च पर्वकाले विशेषतः जपेद्वा नित्यकार्येषु सर्वान् कामानवाप्नुयात् इति श्रीस्कन्दपुराणे सनत्कुमारसंहितायाम् लक्ष्मीसहस्रनामस्तोत्रम् सम्पूर्णम्।